ఓం నమో వెంకటేశాయ. అందరికీ నమస్కారం. ఈరోజు వీడియో దారిద్ర్య దహన గణపతి స్తోత్రం. ఓం సువర్ణ వర్ణ సుందరం సీతైకదంత బంధురం గృహీత పాశమంకుశం వరప్రదాభయప్రదం చతుర్భుజం త్రిలోచనం భుజంగమోపవీతినం प्रफुल्लवारिजासनं भजामि सिन्धुराननं प्रफुल्लवारिजासनं भजामि सिन्धुराननं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकम् प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजं सुवर्णदण्डमण्डितप्रचण्डचारुचामरम् गृहप्रतीर्णसुन्दरं युगक्षणप्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेत् गजेन्द्ररूपिणं षडक्षरस्वरूपिणं भजेत् गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्टमिष्टकर्मनु भजामि तुन्दिलम् महामखेष्टमिष्टकर्मनु भजामि तुन्दिलम् मदौघलुब्धचञ्चलार्कमञ्जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमाननं प्रचण्डमुक्तिदायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदम् स्तोत्रं पठिते तदजस्रमादरात् पुत्री कळत्र स्वजनेषु मैत्री पुमान् भवेद् एकदन्तवरप्रसादात् पुमान् भवेद् एकदन्तवरप्रसादात् इति श्रीमच्छङ्कराचार्यविरचितं दारिद्र्यदहनगणपतिस्तोत्रं सम्पूर्णम्. ప్లీజ్ సబ్స్క్రైబ్, ప్లీజ్ లైక్, షేర్, కామెంట్. మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం. ధన్యవాదములు.